ॐ ब्रह्मास्त्ररूपिणी देवी माता श्री बगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजनतत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम् राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते। राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजनतत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः। लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणम्। राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी। महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला। ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती। जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया। सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी। स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका। मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा। नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा। पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा। अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी। विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला। लोकमाता शिवा सन्ध्या शिवपूजनतत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना। चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी। मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी। रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी। इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी। भक्त। भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम्। राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजनतत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका। ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम् राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिधिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी। मधुकैटभहन्त्री च रक्तबीजविनाशिनी। धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी। रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका। ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी। इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी। वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी। भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम्। राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी। चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी। महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी। भुवनेशी जगन्माता पार्वती सर्वमङ्गला। ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी। वाराही छिन्नमस्ता च तारा काली सरस्वती। जगत्पूज्या महामाया कामेशी भगमालिनी। दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया। सर्वसम्पत्करी देवी सर्वलोकवशङ्करी। वेदवेद्या महापूज्या भक्ताद्वेषी भयङ्करी। स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी। भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका। मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी। नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा। नागिनी नागपुत्री च नागराजसुता उमा। पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा। पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा। अर्धचन्द्रधरी देवी गदामुद्गरधारिणी। सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी। विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया। रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला। लोकमाता शिवा संध्या शिवपूजन तत्परा। धनाध्यक्षा धनेशी च धर्मदा धनदा धना। चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी। मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी। रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी। इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी। भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम् राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम्। भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणि देवी माता श्रीबगलामुखी चिच्छिक्तिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी। महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला। ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती। जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया। सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी। स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्याललिताम्बिका। मेनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा। नागिनी नागपुत्री च नागराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा। पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा। अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी। विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्तिर्धिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजनतत्परा धनाध्यक्षा धनेशी च धर्मदा धनदा धना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली भगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी बगला परमेश्वरी। फलश्रुतिः अष्टोत्तरशतं नाम्नां बगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडा निवारणम् राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितम् भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। इति श्रीरुद्रयामले सर्वसिद्धिप्रद श्रीबगलाष्टोत्तरशतनामस्तोत्रम्।